ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यम् अमृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुजातम् अवशिष्टम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवदोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं चिन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दः स्थितियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वो जायते सर्वं जगदिदं जगदीश्वरी सर्वं जगदिदं मयीमयमेश्वरी सर्वं जगदिदं मयि मच्चेति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरूपम् गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः कर्तरः अर्धेन्दुलसितं तारेण वृद्धम् एकत्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरूपं नादसंग्राम सहितासन्धि सहितावनेशविद्या गणपरुषे निष्णुगायचन्द्रः गणपतिर्देवता ॐ गं गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशवं कुशधार्यं रथं चौर्णं त्रैविघ्राणं वृषभध्वजं रक्तं लम्बोदरं शूलपर्णं रक्तवासनं रक्तगन्धामृताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं चत्वारमच्युतम् आविर्भूतं च सत्वादे पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां नरः। नमो राजपतये नमो गणपतये नमः प्रमथपतये नमस्यास्तु लम्बोदराय दन्ताय विघ्ननाशिने शुभसूताय श्रीवरदमूर्तये नमो नमः।